श्रीविनायकष्टोत्तशतनामावलिं ॐ विनायकाय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ ओं नमः ॐ वं नमः ॐ अव्ययाय नमः ॐ पूता नमः ॐ दक्षाध्यक्षाय नमः ॐ दक्षाध्यक्षा नमः ॐ द्विजप्रिया नमः ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीबलप्रदाय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ शर्वतनया नमः ओम सर्वरे प्रियाय नमः ओम सर्वात्मकाय नमः ओम सृष्टि कर्त्रे नमः ओम देवानि कार्चिताय नमः ओम शिवाय नमः ओम शुद्धाय नमः ओम बुद्धिप्रियाय नमः ओम शांताय नमः ओम ब्रह्मचारिणे नमः ओम गजाननाय नमः ओम द्वैमाद्वराय नमः ओम मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशकायनमः एकदन्ताय नमः ॐ चतुर्बाहवे नमः ॐ नमः ओं चतुराय नमः लम्बोदरा लम्बोदराय नमः ॐ शूर्पकर्णाय नमः ॐ नमः ॐ ब्रह्मवित्तमाय नमः ॐ कालाय नमः ॐ ग्रहपतये नमः ॐ कामिने नमः ॐ सोमसूर्याग्निलोचराय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः निरञ्जनाय नमः ॐ मकल्मषकाय नमः वं स्वयं सिद्धार्चितप्रदायनमः ओं बीजपूरकायनमः अव्यक्ताय नमः ॐ गदिने नमः वरदाय नमः यनमः शाश्वताय नमः ओं कृतिने नमः ॐ विद्वत्प्रियाय नमः ओं वीतभयाय नमः ॐ चक्रिणे नमः ओं इक्षुचाप्रुते नम ओं अब्जोत्पलराय नम ओं नमः नम ओं श्रीहेतव नम ओं नमः ओम कालाद्रिपृद नम ओं जटिने नम द्रचूटा यो अमरेरा नम ओम नागयज्ञोपववीति नम ईक ओं राचुतपद नम ओम व्रतिने नम ओं स्थूलक नम ओम त्रीकर्त नम प्रिया ॐ नमः जनमः स्थूलतुण्डाय नमः जनमः अग्रगण्याय नमः ॐ ग्रामण्ये नमः ॐ गणपा नमः ॐ स्थिरा जनमः वं वृद्धायनमः ॐ सुभगायनमः ॐ नमः जनमः वागीशाय नमः ओं सिद्धिदा नमः हों दुर्वाविल्वप्रियाय नमः ओं कान्ताय नमः ओं पापहारिणे नमः ॐ कृतागमा नमः वं समाहिताय नमः ॐ नमः ॐ नमः ॐ नमः ॐ भक्तकाङ्क्षायनमः नमः ॐ ओं नमः ॐ नमः ॐ ओं नमः ॐ ज्ञानिनेय नमः ॐ मायायुक्ताय नमः ओं मायायुक्ता जनमः ओं दान्तायनमः ओं ब्रह्मिष्ठायनमः ओं भयवर्जिता जनमः ओं प्रमात्यदैत्यभयदाय नमः ॐ व्यक्तमूर्तकय नमः ॐ अमूर्तकाय नमः ॐ पार्वतीशङ्करोत्सङ्गलकिरणोत्सवलललललललललललाननाय नमः ॐ समस्तजगदाधाराय नमः वं वरमूषकवाहनाय नमः वं रुष्टस्तुताय नमः वं प्रसन्नात्मने नमः वं सर्वसिद्धिप्रदायकाय नमः इति विनायकष्टोत्तरशतदिव्यनामार्चनं सम्पूर्णम्